देखिए पूरा सच प्रखर। अभिवादये अहमस्मि गवीश द्विवेदी यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। जम्मू-कश्मीर विधानसभायाः विशेषसत्रस्य अनुष्ठानम् अद्य। पहलगामातङ्क्याक्रमणम् अवलम्ब्य भवेत् विशेषचर्चा। जवाहरलाल नेहरू विश्वविद्यालयस्य छात्रसङ्घनिर्वाचने अध्यक्षपदं समेत्य 3 पदेषु वामदलानां जयः। वर्षदशकात् परम् अखिलभारतीयविद्यार्थिपरिषदा विहितं विशेषप्रदर्शनं। संयुक्तसचिवपदे तावत् तत्र परिषदा विजयः लब्धः। दिल्लीवासिभ्यः अद्य प्रवर्तितानि स्युः आयुष्मान इत्याख्यया योजनया सम्बद्धानि पत्राणि। 70 वर्षीयेभ्यः ततः अधिकवयोवर्गीयेभ्यः च 10 लक्षरूप्यकव्यययुतः प्राप्स्यते अधुना चिकित्सोपचारः। सम्भल जनपदस्य विवादितं जामा मस्जिद हरिहर मंदिर इत्येतदालक्ष्य जनपदोच्चन्यायालयोः अद्य भवेत् वादश्रवणम्। अपरत्र पश्चिमबङ्गालस्य 32,000 शिक्षकैः सम्बद्धां याचिकामालक्ष्य कलकत्तोच्चन्यायालये अपि भवेत् वादश्रवणम्। संयुक्तराज्य अमेरिका विरुद्धं वाणिज्यिककरादिविवादावधौ कनाडादेशस्य नागरिकाः कुर्युः अद्य मतदानं। कंजर्वेटिव पार्टी इत्येतस्य दलस्य नेतुः पियरे पोलिवियरे इत्येतस्य विरुद्धमस्ति कार्नी इत्येतस्य संघर्षः। अथ वार्ताः विस्तरेण। जम्मू-कश्मीर विधानसभायाः विशेषसत्रस्य अद्य अनुष्ठानं भवेत्। तत्रत्ये विशेषसत्रे तावत् पहलगामा आतङ्क्याक्रमणम् अवलम्ब्य विशिष्टा गंभीरा च चर्चा भवेत् इति स्पष्टमेव। ततः पूर्वं तत्र मारितङ्गतेभ्यः श्रद्धाञ्जलिः अपि प्रदास्यते। जवाहरलाल नेहरू विश्वविद्यालयीय छात्रसङ्घस्य निर्वाचनपरिणामाः प्रकाशितं गताः सन्ति। आयसा इत्याख्यस्य छात्रदलस्य नीतीशकुमारः छात्रसङ्घस्य अध्यक्षत्वेन च्युतः जातः। डेमोक्रेटिक स्टूडेंट फेडरेशन इत्येतस्य छात्रदलस्य मनीषा उपाध्यक्षत्वेन अथ मुंतहा फातिमा इत्येषा च महासचिवरूपेण च्युते। तत्रैव अखिलभारतीयविद्यार्थिपरिषदः वैभवमीनाः संयुक्तसचिवपदे निर्वाचितः जातः। तावत् अखिलभारतीयविद्यार्थिपरिषदा विश्वविद्यालयस्य विभिन्नसंयुक्तकेन्द्राणाम् आहत्य 42 पार्षदपदेषु 23 पदानि विजितानि सन्ति इति अवधेयम्। संस्कृतप्राच्यविद्याध्ययनकेन्द्रे तावत् 3 अपि पार्षदपदानि अखिलभारतीयविद्यार्थिपरिषदा विजितानि सन्ति। प्रधानमंत्री जनारोग्य योजनायाः अन्तर्गतम् अद्य दिल्लीवासिभ्यः आयुष्मान इत्येतत् सम्बद्धानि पत्राणि प्रवर्तितानि स्युः। यत्र 70 वर्षीयेभ्यः ततः अधिकवयोवर्गीयेभ्यः च 10 लक्षरूप्यकव्यययुतः चिकित्सोपचारः प्राप्स्यते। पत्रवितरणकार्यक्रमे दिल्ल्याः मुख्यमन्त्रिपदासीना रेखा गुप्ता इत्यसौ अथ केन्द्रीयमन्त्री हरदीपसिंहपुरी इत्यसौ अपि उपस्थितौ स्याताम्। पश्चिमबङ्गालस्य 32,000 शिक्षकैः सम्बद्धां याचिकामालक्ष्य कलकत्तोच्चन्यायालये अद्य वादश्रवणं भवेत्। ज्ञातमेव यत् कलकत्तोच्चन्यायालये 32,000 संख्याकानां प्राथमिकशिक्षकाणां नियुक्तिः स्थगयितुम् आदेशः कृतः आसीत्, यस्य च विरोधे विविधयाचिकाः पञ्जीकृताः आसन्। एतासु याचिकासु पश्चिमबङ्गालप्राथमिकशिक्षामण्डलस्य अथ कतिपयानां चितानां शिक्षकाणां याचिकाः सम्मिलिताः सन्ति। पूर्वमेतत् प्रकरणं न्यायमूर्तिनोः सोमेन सेन अथ स्मिता दास इत्यनयोः पीठे आसीत्। परं न्यायमूर्तिः सोमेन सेन व्यक्तिगतकारणैः एतस्मात् वादप्रकरणात्
आत्मानं मुक्तं कृतवान्। अधुना च मुख्यन्यायाधीशः एतत् वादप्रकरणं न्यायमूर्तिनः तपोव्रतचक्रवर्तिनः अध्यक्षता संवलिताय नूतनखण्डपीठाय प्रदत्तवान्। प्रधानमंत्री नरेंद्र मोदी उक्तवान् यत् पहलगाम इत्यस्य आतङ्क्याक्रमणस्य दोषिणः अवश्यं दण्डयिष्यन्ते, अथ च पीडिताः अपि न्यायं प्राप्स्यन्ति। मन की बात इत्येतस्मिन् कार्यक्रमे प्रधानमंत्री उक्तवान् यत् आक्रमणकारिणः आतङ्किनः कदापि स्वीये दुष्टसङ्कल्पे सफलतां न प्राप्स्यन्ति इति। कार्यक्रममाध्यमेन तावत् देशवासिभ्यः असौ प्रकृत्या सह सम्पृक्तिपरं सन्देशमपि प्रदत्तवान्। प्रधानमंत्री जनान् अध्यर्थितवान् यत् ते अधिकाधिकसङ्ख्यायाम् एक पेड़ माँ के नाम इत्येतेन अभियानेन सह युक्ताः भवेयुः। सहैव असौ कृषिकार्ये नूतनप्रविधेः प्रयोगाणाम् अथ जनानाम् इच्छाशक्तेः अपि उल्लेखं कृतवान्। पहलगाम इत्यत्र आक्रमणस्य अनन्तरं FBI इत्यस्य निदेशकः काश पटेलः भारताय पूर्णसमर्थनपरं वचनं ख्यापितवान्। काश पटेलः उक्तवान् यत् आतङ्क्याक्रमणे सर्वान् पीडितान् प्रति अस्माकं पूर्णसहानुभूतिः अस्ति। तस्य कथनमस्ति, पहलगाम इत्यत्र जातम् आक्रमणं विश्वस्मिन् आतङ्कवादकारणेन भविष्यमाणानि दुष्टाचरणपराणि सङ्कटानि इङ्गितीकरोति। इतः पूर्वं संयुक्तराज्यामेरिकीयः राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ अपि प्रधानमन्त्रिणा नरेन्द्रमोदिना सह दूरभाषया सम्भाषणं कृतवान् आसीत्। अथ आतङ्क्याक्रमणे मृतानां जनानां परिवारान् प्रति स्वीयसहानुभूतिम् अभिव्यक्तवान् आसीत्। ट्रम्प इत्यसौ पहलगाम इत्यत्र जातम् एतत् आतङ्क्याक्रमणं भृशं निन्दितवान् आसीत्, अथ एतत् जघन्यापराधत्वेन संसूचितवान् आसीत्। सहैव एतस्मिन् प्रकरणे भारताय असौ पूर्णसमर्थनमपि अभिव्यक्तवान्। एकत्वदृष्टिस्थापनार्थं भाषा संसारस्य प्रमुखस्थानं। तावदेतस्मिन् सन्दर्भे संस्कृत-तमिळ-भाषयोः अपि समास्थितिः। अस्मदीयः सहयोगी डॉक्टर नारायणदत्तमिश्रः अचिरादेव वाराणसीस्थस्य काशी हिन्दुविश्वविद्यालयस्य संस्कृताचार्येण डॉक्टर प्रियव्रतमिश्रेण सह एतद्विषयसम्बद्धमेव लघुसंवादं साधितवान्। भारते भाषा वैविध्यमस्ति, तावत् तत्र संस्कृतस्य अपि स्थानं विशिष्टं, तमिळ्भाषायाः अपि विशिष्टस्थानम्। अद्य एतत् सम्बद्धमेव तत्र संवादविशेषं नाम लघुसंवादविशेषं साधयितुं वयं साधितसम्पर्काः स्मः डॉक्टर प्रियव्रतमिश्रेण सह। महोदय, अहं ज्ञातुकामः यत् कथं तत्र संस्कृत-तमिळ्भाषयोः नाम शब्दनैर्भर्यम् अस्ति इति। एवं वस्तुतः संस्कृतभाषा अपि प्राचीना वर्तते, तमिळ्भाषा अपि बहु प्राचीना वर्तते। यदि तमिळ्भाषायाः साहित्यं वयम् अवलोकयामः तदानीम् अस्याः भाषायाः प्राचीनत्वं वयं ज्ञातुं शक्नुमः। उभयोः भाषयोः अस्ति कश्चन सम्बन्धः, नूनमेव सम्बन्धः अस्ति। यतोहि आर्यभाषापरम्परायां संस्कृतभाषायाः प्रभावः दृश्यते, द्रविडभाषापरम्परायां तमिळ्भाषायाः प्रभावः दृश्यते चेदपि भाषापरिवारः भिन्नश्चेदपि तथापि उभयोः भाषयोः मध्ये अस्ति कश्चन सम्बन्धः। यथा बहूनि संस्कृतपदानि वयं तमिळ्भाषायां तत्रत्य दक्षिणदेशभाषायां कन्नडभाषायां तेलुगुभाषायां मलयाळं भाषायां बहुधा अस्माभिः दृश्यन्ते। यतोहि अहं तत्र आसं, मम अध्ययनं तत्रैव प्रावर्तत, प्रायशः 10-12 वर्षाणि तत्र आसम्, अतः अहं तत्रत्यामपि भाषां जानामि। अतः बहूनि संस्कृतपदानि तत्र तत्तद्भाषासु दृश्यन्ते एव। किञ्च केचन विशिष्टाः शब्दाः, प्राचीनाः शब्दाः तमिळ्भाषायां सन्ति, ये च शब्दाः संस्कृतमूलाः इति वक्तुं न शक्यन्ते। अतः तद्भाषायाः अपि स्वकीयं किञ्चित् वैशिष्ट्यम् अस्ति एव। अनेन प्रकारेण द्वयोः प्राचीनभाषयोः यद्यपि सम्बन्धः अस्ति तथापि स्वस्ववैशिष्ट्यमपि तयोः भाषयोः अस्ति।
अतः कस्य प्राचीनत्वम् इत्यादिकं तु वक्तुं न शक्यते, तथापि उभयोः सम्बन्धस्तु गभीरो वर्तते इति अहं दृढतया वक्तुं शक्नोमि। सोदाहरणं किमपि प्रतिपादयति, यथा चिकुरशब्दः वा अथवा एवं तत्र प्राचीन तमिळ् साहित्यं यदि पश्यामश्चेत् बहवः शब्दाः तत्र अवधानम् इत्यादि शब्दाः सन्ति संस्कृतभाषायां, ते शब्दाः तत्रापि प्रयुज्यन्ते एव। अतः द्वयोः सम्बन्धस्तु अस्ति। साक्षात् इदानीम् उदाहरणं न स्मरामि, परन्तु प्राचीनसाहित्यं तमिळ्भाषायाः साहित्यं, यतोहि तमिळ्भाषायां विपुलं साहित्यं रचितं, यथा भारतमण्डपम् एवं भारतमण्डपम् एवमेव संस्कृतशब्दः एव सः इदानीं जातः एवम्। अतः द्वयोः भाषयोः साङ्गत्यं तादात्म्यं तु अवश्यमेव अस्ति। प्राचीनदृशा उभयोः अस्ति। कस्य प्राचीनत्वम् इति तु ऐतिहासिकाः एव वदन्ति, परन्तु उभयोः सम्बन्धस्तु अस्ति एव। तर्हि भाषाद्वयगतसम्बन्धम् असौ महोदयः तत्र विशदितवान्। अहं दृश्याङ्कनकारेण ललितेन सह नारायणदत्तमिश्रः, DD न्यूज़, वाराणसीतः। इंडियन प्रीमियर लीग इत्याख्यायां प्रथितायां क्रिकेट प्रतियोगितायां ह्यः स्पर्धाद्वयम् अभवत्। प्रथमस्पर्धायां मुम्बै इंडियन्स लखनऊ सुपर जायंट्स इत्येतयोः दलयोः मध्ये संघर्षः अभवत्, यत्र मुम्बै इंडियन्स इत्येतत् दलं लखनऊ सुपर जायंट्स इत्येतत् दलं सम्प्रभुत्वं 54 धावनाङ्कैः पराजितवत्। अथ द्वितीयायां स्पर्धायां रॉयल चैलेंजर्स बेंगलुरु दिल्ली कैपिटल्स इत्येतयोः दलयोः मध्ये संघट्टः जातः। अत्र तावत् रॉयल चैलेंजर्स बेंगलुरु इत्येतत् दलं दिल्ली कैपिटल्स इत्येतत् दलं षट्स्तोभरक्षापुरस्सरं पराजितवत्। एतस्यां स्पर्धायां स्पर्धाक्रीडकरूपेण सम्माननेन कृणाल पाण्ड्या इत्यसौ सभाजितः जातः। अद्य तावत् राजस्थान रॉयल्स गुजरात जायंट्स टाइटन्स इत्यनयोः दलयोः मिथः संघट्टः स्यात्। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।